నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం జీవితంలో ప్రతి పనిలోనూ ఆటంకాలు మరియు శత్రువులు ఏర్పడుతూ ఉంటారు అలాంటి సమయంలో శ్రీ గురు దత్తాత్రేయుల వారి నామస్మరణ చేస్తే ఆటంకాలు మరియు శత్రు బాధలన్నీ తొలగిపోతాయి ఈరోజు ఈ వీడియోలో దత్తాత్రేయ స్వామి యొక్క అత్యంత శక్తివంతమైన స్తోత్ర రూపంలో ఉన్న మంత్రాన్ని పఠిద్దాం ఈ స్తోత్ర రూపంలో ఉన్న మంత్రాన్ని ప్రతిరోజు ఉదయాన్నే తమ తమ కార్యాలకు వెళ్ళే సమయంలో నూట ఎనిమిది సార్లు విని వెళ్తే చాలు ఎటువంటి ఆటంకాలు లేకుండా తలపెట్టిన ప్రతి కార్యం విజయము మరియు సంపదలు కలుగుతాయి కనుక ఈ దత్తాత్రేయుల వారి రూప మంత్రాన్ని వినండి పఠించండి దత్తానుగ్రహానికి పాత్రలు దత్తాత్రేయ స్తోత్ర రూప మంత్రం దిగంబరం భస్మ విలేపితాంగం బోధాత్మకం ముక్తికరం ప్రసన్నం నిర్మాణ సంశామతనుం భజేహం दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्म समाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्मविलेपिताङ्गं विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणशं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्मविलेपिताङ्गं विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणसं श्यामतनुं भजेहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्मविलेपिताङ्गं विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेहं दत्तात्रेयं ब्रह्म दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्याम भजेऽहं दत्तात्रेयं ब्रह्म दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तम् दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेऽहम् दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्म दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणशंश्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नम् निर्माणसं श्यामतनुं भजेहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्मविलेपिताङ्गं विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणसं श्यामतनुं भजेहं दत्तात्रेयं ब्रह्म दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणसं श्याम भजेऽहं दत्तात्रेयं ब्रह्म दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्याम भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तम् दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेहम् दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणसं श्यामतनुं वजेऽहं दत्तात्रेयं ब्रह्म समाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्म विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणशं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नम् निर्माणसं श्याम तनुं दत्तात्रेयं ब्रह्मसमाधियुक्तं दिगम्बरं भस्मविलेपिताङ्गं विलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेहं दत्तात्रेयं ब्रह्म समाधियुक्तं दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं वजेहं भजेऽहं दत्तात्रेयं ब्रह्म दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं वजेहं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तम् दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्माणसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तम्